वानराननायै नमः वानरम् आवाहयामि स्थापयामि पूजयामि वृक्षाक्षै नमः वृक्षाक्षीम् आवाहयामि स्थापयामि पूजयामि कीकराक्षै नमः कीकराक्षीम् आवाहयामि स्थापयामि पूजयामि बृहत्तुण्डायै नमः बृहत्तुण्डाम् आवाहयामि स्थापयामि पूजयामि सुरात्रियायै नमः सुरात्रियाम् आवाहयामि स्थापयामि पूजयामि कपालहस्तायै नमः कपालहस्तम् आवाहयामि स्थापयामि पूजयामि रक्ताक्षै नमः रक्ताक्षीम् आवाहयामि स्थापयामि पूजयामि शुष्कै नमः शुष्कैम् आवाहयामि स्थापयामि पूजयामि सेन्यै नमः सेनम् आवाहयामि स्थापयामि पूजयामि कपोतिकायै नमः कपोतिकम् आवाहयामि स्थापयामि पूजयामि पाशहस्तायै नमः पाशहस्तम् आवाहयामि स्थापयामि पूजयामि दण्डहस्तायै नमः दण्डहस्तम् आवाहयामि स्थापयामि पूजयामि प्रचण्डायै नमः प्रचण्डम् आवाहयामि स्थापयामि पूजयामि चन्द्रविक्रमायै नमः चन्द्रविक्रमम् आवाहयामि स्थापयामि पूजयामि शिशुघ्ने नमः शिशुघ्नम् आवाहयामि स्थापयामि पूजयामि पापहन्त्रे नमः पापहन्त्रम् आवाहयामि स्थापयामि पूजयामि काल्यै नमः काल्यम् आवाहयामि स्थापयामि पूजयामि रुधिरपायिन्यै नमः रुधिरपायिनम् आवाहयामि स्थापयामि पूजयामि वसाधयायै नमः वसाधम् आवाहयामि स्थापयामि पूजयामि गर्भभक्ष्यायै नमः गर्भभक्ष्याम् आवाहयामि स्थापयामि पूजयामि शवहस्तायै नमः शवहस्तम् आवाहयामि स्थापयामि पूजयामि आन्त्रमालिन्यै नमः आन्त्रमालिनीम् आवाहयामि स्थापयामि पूजयामि स्थूलकेश्यै नमः स्थूलकेशौ आवाहयामि स्थापयामि पूजयामि बृहत्कुक्षै नमः बृहत्कुक्षौ आवाहयामि स्थापयामि पूजयामि सर्पास्यायै नमः सर्पास्यम् आवाहयामि स्थापयामि पूजयामि प्रेतवाहिन्यै नमः प्रेतवाहिनीम् आवाहयामि स्थापयामि पूजयामि दन्तशूककरायै नमः दन्तशूकरम् आवाहयामि स्थापयामि पूजयामि क्रौञ्च्यै नमः क्रौञ्चौ आवाहयामि स्थापयामि पूजयामि मृगशीर्षायै नमः मृगशीर्षम् आवाहयामि स्थापयामि पूजयामि विषाननायै नमः विषाननम् आवाहयामि स्थापयामि पूजयामि व्याप्तास्यायै नमः व्याप्तास्यौ आवाहयामि स्थापयामि पूजयामि धूमनिश्वासायै नमः धूमनाश्वासम् आवाहयामि स्थापयामि पूजयामि व्योमोक्तरुणधृषे नमः व्योमोक्तरुणधृषम् आवाहयामि स्थापयामि पूजयामि कापिन्यै नमः कापिनीम् आवाहयामि स्थापयामि पूजयामि शोषणदृष्ट्यै नमः शोषणदृष्टौ आवाहयामि स्थापयामि पूजयामि कोटर्यै नमः कोटरीम् आवाहयामि स्थापयामि पूजयामि स्थूलनासिकायै नमः स्थूलनासिकम् आवाहयामि स्थापयामि पूजयामि विद्युत्प्रभायै नमः विद्युत्प्रभाम् आवाहयामि स्थापयामि पूजयामि बलाकास्यायै नमः बलाकास्यम् आवाहयामि स्थापयामि पूजयामि मार्ज्यायै नमः मार्जनम् आवाहयामि स्थापयामि पूजयामि कटकूटरायै नमः कटकूटम् आवाहयामि स्थापयामि पूजयामि अट्टाङ्गसायै नमः अट्टाङ्गहासम् आवाहयामि स्थापयामि पूजयामि कामाक्षी नमः